श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुन उवाच, ये शास्त्रविधिमुसृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठातुका कृष्ण सत्त्वमाहो रजस्तमः। श्री भगवान् उवाच, त्रिविधा भवति श्रद्धा, देहिनां सा स्वभावजा, सात्विकी राजसी चैव, तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत, श्रद्धामयोऽयं पुरुषः, यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः, प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः, दम्भाहङ्कारसंयुक्ताः, कामरागबलान्विताः। कर्षयन्तः शरीरस्थं भूतक्राममचेतसः, मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः, यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुस्सत्त्वबलारोग्यसुखप्रीतिविवर्धनाः, रस्यास्निग्धास्थिरा हृद्याः, आहारः सात्विकप्रियाः। कट्वं ललवणात्युष्णतीक्ष्णरुक्षविदाहिनः, आहारा राजसस्येष्टाः, दुःखशोकामयप्रदाः। यातयामं गतरसं भूतिपर्युषितं च यत्, उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिः यज्ञः इति पृष्टो य इज्यते, यष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत्, इज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं, श्रद्धाविरहितं यज्ञं तामसं परिचक्ष्यते। देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवं, ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत्, स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनःप्रसादसौम्यत्वं मौनमात्मविनिग्रहः, भावसंशुद्धिरित्येतत् तपोमानसमुच्यते। श्रद्धया परया तप्तं तपस्तत्रिविधं नरैः, अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्ष्यते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं, मूढग्राहेणात्मनो यत् पीडया क्रियते तपः, परस्योसादनार्थं वा तत्तामसमुदाहृतं। दातव्यमिति यद्दानं दीयतेऽनुपकारिणे, देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः, दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम्। आदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते, असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधस्मृतः, ब्रह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा। तस्मादोमित्युदाहृत्य यज्ञदानतपःक्रियाः, प्रवर्तन्ते विधानोक्ताः हततं ब्रह्मवादिनां। तदित्यनभिसन्धाय फलं यज्ञतपःक्रियाः, दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः। सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते, प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते। यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते, कर्म चैव तदर्थीयं सदित्येवाभिधीयते। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत्, असदित्युच्यते पार्थ, अच तत्प्रेत्य नो इह।
तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः।